शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम्। ॐ श्री परमात्मने नमः। अथ विष्णुसहस्रनामस्तोत्रम्। यस्य स्मरणमात्रेण जन्म संसारबन्धनात् विमुच्यते नमस्तस्यै विष्णवे प्रभविष्णवे। नमः समस्तभूतानामादिभूताय प्रभुते अनेकरूपरूपाय विष्णवे प्रभविष्णवे। वैशम्पायनोवाच श्रुत्वा धर्मानशेषेण पावनानि च सर्वशः युधिष्ठिर शान्तनवं पुनरेवाभ्यभासत। युधिष्ठिर उवाच किमेकं दैवतं लोके किं वाप्येकं परायणं स्तुवन्तकमर्चन्त प्राप्नुयुर्मानवा शुभम्। को धर्म सर्वधर्माणां भवतः परमो मतः किं जपमुच्यते जन्तु जन्म संसारबन्धनात्। भीष्मोवाच जगत्प्रभुं देवदेवमनन्तं पुरुषोत्तमं स्तुवन्नाम सहस्रेण पुरुष शाश्वतोस्थितं तमेव चार्जय नित्यं भक्त्या पुरुषमव्ययम्। ध्यायन् स्तुवन् नमश्च यजमानस्तमेव च अनादिनिधनं विष्णु सर्वलोकमहेश्वरं लोकाध्यक्षं स्तुवन् नित्यं सर्वदुःखातिगो भवेत्। ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतद्भवोद्भवम्। एष मे सर्वधर्माणां धर्मोऽधिकतमो मतः यद्भक्त्या पुण्डरीकाख्यं स्तवैरर्चेन्नरः सदा। परमं जो महत्तेज परमं जो महत्तप परमं जो महद्ब्रह्म परमं जो परायणं पवित्राणां पवित्रं जो मङ्गलानां च मङ्गलं दैवतं देवतानां च भूतानां जो वयपिता। यत सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिंश्च प्रलयं यान्ति पुनरेव युगक्षये। तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णुनाम सहस्रमे शृणु पापभयापहम्। यानि नामानि गौणानि विख्यातानि महात्मना ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये। ॐ विश्वं विष्णु वषट्कारो भूतभव्य भवत्प्रभु भूतकृद्भूतकृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः। अव्यय पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योग योग वेदं नेता प्रधान पुरुषेश्वर। नारसिंह वपु श्रीमान् केशव पुरुषोत्तम सर्व सर्व शिवस्थाणु भूतादिनिधिरव्यय सम्भवो भावनो भर्ता प्रभव प्रभुरीश्वर। स्वयंभू शम्भुरादित्य पुष्कराख्यो महास्वन अनादिनिधनो धाता विधाता धातुरुत्तमः। अप्रमेयो हृषिकेश पद्मनाभो मरप्रभु विश्वकर्मा मनुस्वष्टा स्तविष्ट स्तविरो ध्रुव अग्राह्य शाश्वत कृष्णो लोहिताख्य प्रतर्दनः प्रभुत स्त्रीककृद्धाम पवित्रं मङ्गलं परम्। ईशानः प्राणद प्राणो ज्येष्ठश्रेष्ठ प्रजापति हिरण्यगर्भभूगर्भो माधवो मधुसूदनः। ईश्वरो विक्रमी ध्वनि मेधावी विक्रमक्रमम् अनुत्तमो दुराधर्ष कृतज्ञ कृतिरात्मवान्। सुरेशः शरणं शर्म विश्वरेता प्रजाभव अहं संवत्सरो व्याळ प्रत्यय सर्वदर्शनम्। अज सर्वेश्वर सिद्ध सिद्ध सर्वादिरच्युत वृषकपिरमेयात्मा सर्वयोग विनिश्रुत। वसुर्वसुमना सत्य समात्मा समितः सम अमोघ पुण्डरीकाख्यो वृषकर्मा वृषाकृति। रुद्र बहुशिरा बभू विश्वजोनि शुचिस्रवा। अमृतः शाश्वतः स्थाणुर्वरारोहो महातपा। सर्वगः सर्वविद्भानु विश्वक्सेनो जनार्दन। वेदो वेद वेदव्यङ्गो वेदाङ्गो वेदविक्रमी। लोकाध्यक्ष सुराध्यक्षो धर्माध्यक्ष कृताकृतः। चतुरात्मा चतुर्व्यूह चतुर्दंष्ट्र चतुर्भुज। भाजिष्णु भोजनं भोक्ता सहिष्णु जगदान्दिज। अनघो विजयो जेता विश्वजोनि पुनर्वसु। उपेन्द्रो वामन प्रांशुरमोघ शुचिरुर्जितः। अतीन्द्रः संग्रह सग्रो धृतात्मा नियमो जम। वेदो वैद्य सदा योगी विरहा माधव मधु। अतीन्द्रियो महामायो महोत्साहो महाबलः। महाबुद्धि महावीर्यो महाशक्ति महाद्रुति। अनिर्वेश्य वपु श्रीमान् मेयात्मा महादृग्धृक्। महेश्वासो महीभर्ता श्रीनिवासः शताङ्गति। अनिरुद्ध सुरानन्दो गोविन्दो गोविन्दाङ्पति। मरीचिदमनोहंस सुपर्णो भुजगोत्तमः। हिरण्यनाभः सुतपा पद्मनाभः प्रजापतिः। अमृतो सर्वदृक्सिंह सन्धाता सन्निमान् स्थिरः। अजो दुर्मर्षण शास्ता विश्रुतात्मा सुरारिहा। गुरुर्गुरुर्तमो धाम सत्य सत्य पराक्रमः। निमिष निमिष स्रग्वि वाचस्पतिरुदारधि। अग्रणी ग्रामणी श्रीमान् नायनेता समीरण। सहस्रमूर्धा विश्वात्मा सहस्राख्य सहस्रपात्। आवर्तनो निवृतात्मा सम्पृत सम्प्रमर्दन। अहं संवर्तको वर्णिरनिलो धरणीधरः। सुप्रसाद प्रसन्नात्मा विश्वधृक् विश्वधृक् विभु। सत्कर्ता सत्कृत साधुर्जहुर्नारायणो नरः। असंख्यायो प्रमेयात्मा विशिष्ट शिष्टकृच्छुचि। सिद्धार्थ सिद्ध संकल्प सिद्धिद सिद्ध साधन। वृषाहि वृषभो विष्णु वृषपर्वा वृषोदरः। वर्धनो वर्धमानश्च विविक्तः श्रुतिसागर। सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदेवसु। नैकरूप बहुद्रूप शिपिविष्ट प्रकाशन। ओजस्तेज द्वितीधर प्रकाशात्मा प्रतापन। रुद्ध स्पष्टाक्षरो मंत्र चन्द्राशु भास्कर ज्योति। अमृतांशुद्भवो भानु शशिबिन्दु सुरेश्वर। औषधं जगत सेतु सत्यधर्म पराक्रम। भूत भव्य भवत्नाथ पवन पावनोन्नळ। कामहा कामकृत्कान्त काम काम प्रद प्रभु। जुगादिकृत जुगवर्तो नैकमायो महासनम्। अदृश्य व्यक्तरूपश्च सहस्रति अनन्तजित्। इष्ट विशिष्ट शिष्टेष्ट शिखण्डी नहुषो वृष। क्रोधहा क्रोधकृत्कर्ता विश्वबाहु महीधर। अच्युत प्रतिथ प्राण प्राणदो वासवानुज। अपाङ्निधिरधिष्ठानमप्रमत्त प्रतिष्ठित। स्कन्द स्कन्दधरो धूर्जो वरदो वायुवाहनम्। वासुदेव बृहद्भानुरादिदेव पुरन्दर। अशोकस्तारणस्तार सुरसौरी जनेश्वरः। अनुकूल शतावर्ती पद्मी पद्मनिभेक्षण। पद्मनाभो रविन्दाक्ष पद्मगर्भ शरीरभृत्। महार्धिरुद्धवृद्धात्मा महाख्यो गरुडध्वज। अतुल शरभो भीमो समजज्ञो हविर्हरि। सर्वलक्षणलक्षणो लक्ष्मीमान् समितिं जय। विक्षरो रोहितो मार्गो हेतु दामोदरस। महीधरो महाभागो वेगवान मितासन। उद्धव क्षोभणो देव श्रीगर्भ परमेश्वर। करणं कारणं कर्ता विकर्ता गहनो गुह। व्यवसायो व्यवस्थान संस्थान स्थान ध्रुव। परर्धि परम स्पष्ट तुष्ट पुष्ट शुभेक्षण। राम विराम विरजो मार्ग नेयो नयो नय। वीर शक्ति मतां श्रेष्ठो धर्मो धर्म विदुत्तम। वैकुंठ पुरुष प्राण प्राणद प्रणव पृथु। हिरण्य गर्भ शत्रुघ्नो व्याप्त वायुरधोक्षज। ऋतु सुदर्शन काल परमेष्टि परिग्रह। उग्रसंवत्सरो दक्षो विश्रामो विश्वदक्षिणम् विस्तारस्थावरस्थाणु प्रमाणं बीजमव्ययम् अर्थोऽनर्थो महाकोशो महाभोगो महाधनम् अनिर्वर्णस्तविष्टो भूधर्मयूपो महामख नक्षत्र नेमि नक्षत्री क्षमक्षाम समीहन यज्ञ इज्यो महाजश्च क्रतुसत्रं शताङ्गति सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुव्रत सुमुख सूक्ष्म सुमेधो सुखदश्रुत मनोहर जित क्रोधो वीरबाहु विदारण स्वापन स्ववेशो व्यापी नैकात्मा नैककर्मकृत वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वर धर्मकृत धर्मकृत धर्मी सत्सत्क्षरमक्षरम् अभिज्ञाता सहस्रांशु विधाता कृतलक्षण गभस्ति निमित्तस्त्वं सिंहभूत महेश्वर आदिदेवो महादेवो देवेशो देवभृद्गुरु उत्तरो गोपति गोप्ता ज्ञानगम्य पुरातन शरीरभृतकृत भोक्ता कपीन्द्र भूरि दक्षिण सोमापमृतप सोम पुरुजित पुरुषोत्तम विनयो जय सत्यसन्धो दर्शः सत्त्वतांपति जीवो विनयता साक्षी मुकुन्दो मितविक्रम अम्बोनिधिरनन्तात्मा महोदधि सन्तक अजो महार स्वभावो जिता मित्र प्रमोदन आनन्दो नन्दनो नन्द सत्यधर्मा त्रिविक्रम महर्षि कपिलाचार्य कृतज्ञो मेदिनीपति त्रिपद त्रिपदाध्यक्षो महाशृङ्ग कृतान्तकृत महावराह गोविन्द सुषेण जनकाङ्गदी गुह्यो गभीरो गहनो गुप्तश्चक्र गदाधर वेधसङ्गजित कृष्ण दृढ सङ्कर्षणच्युत वरुणो वारुणो वृक्ष पुष्कराख्यो महामना भगवान् भगवानन्दी वनमाळी हलायुध आदित्यो ज्योतिरादित्य सहिष्णु गतिसत्तम सुधर्मा खण्डपरशु दारुणो द्रविणप्रदः त्रिविजुक् सर्वदिग्व्यासो वाचस्पतिरजो निज त्रिसामा सामग साम निर्वाणं भेषजं विषक् सन्न्यास कृच्छम शान्तो निष्ठा शान्तिपरायणम् शुभाङ्ग शान्तिद स्रष्टा कुमुद कुबलेशय गोहति गोपति गोप्ता वृषभाख्यो वृषप्रिय अनिर्वर्ति निवृतात्मा संक्षिप्ता क्षमाकृच्छिव श्रीवत्स वक्षा श्रीवास श्रीपति श्रीमतांबर श्रीद श्रीश श्रीनिवास श्रीनिधि श्रीविभावन श्रीधर श्रीकर श्रेय श्रीमान लोकत्रयश्रेय स्वाख्यसंग शतानन्दो नन्दी ज्योति गणेश्वर विजितात्मा विधेयात्मा सत्कीर्ति छिन्न संशय उत्तीर्ण सर्वतश्चक्षुरनिश शाश्वत स्थिर भूषयो भूषणो भूति विशोक शोकनाशनम् अर्चिष्मान चित कुंभ विशुद्धात्मा विशोधन अनिरुद्ध प्रतिरथ प्रद्युम्न मित विक्रम कालनेमि निहावीर सौरीशूरजनेश्वर त्रिलोकात्मा त्रिलोकेश केशव केशहारी कामदेव कामपाल कामिकान्त कृतागम अनिर्वेश्य वपुर्विष्णु वीरनन्तो धनञ्जय ब्रह्मण्यो ब्रह्मकृत ब्रह्मा ब्रह्म ब्रह्म विवर्धन ब्रह्मविद ब्रह्मणो ब्रह्मी ब्रह्मज्ञो ब्रह्मणप्रिय महाकर्मो महाकर्मा महातेजो महारग महाकर्तृ महायज्ञ महायज्ञो महाहवि सत्य सत्य प्रिय स्तोत्रं स्तुति स्तोत्रारण प्रिय पूर्ण पूर्णयता पुण्य पूर्ण कीर्तिरनामय मनोजवस्तीर्थकरो वसुरेता वसुप्रद वसुप्रदो वासुदेवो वसुर्वसुमनाहवि सद्गति सत्कृति सत्ता सद्भूति सत्परायण सुरसेनो जजुश्रेष्ठ श्रीनिवास सुयामुन भूतावासो वासुदेवो सर्वासु निलयो नल दर्पहा दर्पदो दृप्त दुर्धरापराजित विश्वमूर्ति महामूर्ति विश्वमूर्तिरमूर्तिमान अनेक मूर्तिरव्यक्त शतमूर्ति शताननम् एकोनैक सर्वककिं यत्प्रदमनुमुत्तमं लोकबन्धु लोकनाथ माधवो भक्तवत्सल सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्दनाङ्गदी विरहा विषम शून्यो घृताशिरचलश्चलः। अमानी मानदो मान्यो लोकस्वामी त्रिलोकधृक् सुमेधा मेधजो धन्य सत्यमेधा धराधर तेजोवृचो द्रुतिधर सर्वशस्त्रभूतांबर प्रग्रहो निग्रहो व्यग्रो नैकशृङ्ग गदाग्रज चतुर्मूर्ति चतुर्बाहु चतुर्व्यूह चतुर्गति चतुरात्मा चतुर्भाव चतुर्वेद विवेकपात् सामवर्तो निवृतात्मा दुर्जयो दुरतिक्रम दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिहा शुभांग लोकसारंग सुतन्तुस्तन्तुवर्धन इंद्रकर्मा महाकर्मा कृतकर्मा कृतागम उद्धव सुंदर सुन्दो रत्ननाभ सुलोचन अर्कोवाजसन शृंगी जयंत सर्वविजयी सुवर्ण बन्धुर क्षव्य सर्वभागी सुरेश्वर महाह्रदो महागर्तो महाभूतो महानिधि कुमुद कुंदर कुंद पर्जन पावनोन्नील अमृत समृत वपो सर्वज्ञ सर्वतोमुख सुलभ सुव्रत सिद्ध शत्रुजित शत्रुतापन न्यग्रधो द्वंबर स्वस्थ स्थाणुरंध्रानिषूदन सहस्रार्ची सप्तजिह्वा सप्तैधा सप्तवाहन अमूर्तिरमोघ चिन्त्यो भयकृत भयनाशन अणुबृहत् कृशस्थूलो गुणभ्रू निर्गुणो महान् अधृत सद्रुत स्वास्थ्य प्राग्वंशो वंशवर्धन भारकृत्थितो जोगी जोगीश सर्वकामद आश्रम श्रमण ख्याम सुपर्णो वायुवाहन धनुर्धरो धनुर्वेदो दण्डो दमयिता दम अपराजितः सर्वसहो नियन्ता नियमो जम विहाय सगति ज्योति सुरुचि हृतवृद्विभु रविर्विरोचनो सूर्य सविता रविलोचन अनन्तो हृतवृद्भोक्ता सुखदो नैकजोग्रज अनिर्वर्ण सदामर्षि लोकाधिष्ठानमद्भुत सनात् सनातन तम कपिल कपिरप्यय स्वस्तिद स्वस्तिकृत स्वस्ति स्वस्तिद स्वस्ति दक्षिण अरौद्र कुण्डली चक्री विक्रमूर्जित शासन शब्दातिग शब्दसह शरीर सर्वरिकर अक्रूर पेशलो दक्षो दक्षिण क्षमणांबर विद्युत्तमो वितभय पुण्य श्रवण कीर्तन उत्तारण दुष्कृतिहा पुण्य दुःस्वप्न नाशन विरहारक्षण सन्तो जीवन पर्यवस्थित अनन्तो ऋतनन्त श्रीजितमन्युभयापह चतुरस्थो गभीरात्मा व्यदिशो व्यदिशो दिश अनादि भृभुवो लक्ष्मी सुवीरो रुचिराङ्गदः जननो जन्म जन्मादि भीमो भीम पराक्रम आधार निलयो धाता पुष्पहास प्रजारग ऊर्ध्वग सत्पथाचार प्राणद प्रणवपण प्रमाणं प्राणनिलय प्राणभृत् प्राणजीवन तत्त्व तत्त्व विवेकात्मा जन्म मृत्यु जरातिग भृभुवस्वस्तरुस्तार सविता प्रपितामह यज्ञो यज्ञपति यज्वा यज्ञाज्ञो यज्ञवाहन यज्ञभृत् यज्ञकृत् यज्ञी यज्ञभृत् यज्ञसाधन यज्ञान्तकृत् यज्ञगुह्य मन्मात् मन्माद एव च आत्मजोनि स्वयं जातो वैख्यान सामगायन देवकी नन्दन स्रष्टा क्षितिश पापनाशन शङ्खभृत् नन्दकी चक्री साङ्गधन्वा गदाधर रथाङ्ग पाणिरक्षोभ्य सर्वप्रहरणायुध ॐ नमः इति। ॐ नमो भगवते वासुदेवाय। श्री जगन्नाथं समर्पणम् अस्तु।